श्रीमन्नारायणीयम् अथ द्विसप्तातितमं दशकम् अक्रूर आगमनम्। कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीनहृदय सहि गान्धिनेयम् आहूय कार्मुकमकच्चलतो भवन्तम् आनेतुमेन महिनो दयिनाथ सायिन्। अक्रूर एष भवदङ्घ्रि परश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरि तरं बभार। सोऽयं रथेन सुकृति भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात्। द्रक्ष्यामि वेदशतगीत गतिं पुमांसम् प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम्। किं वक्ष्यते सकलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन् मयमेव मार्गम्। भूय क्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरिविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्ष। पश्यन्न वन्दत भवत् विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजनाहि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्। सायंस गोपभवनानि भवच्चरित्र गीतामृतप्रसुतकर्ण रसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिम् अन्वयासीत्। तावत् दर्श पशुदोह विलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयम् अग्रजवन्तमन्तर्ब्रह्मानुभूतिरससिन्धुम् इवोद्वमन्तम्। सायन्तनाप्लवविशेष विविक्तगात्रौ द्वौ पीत नीलरुचिराम्बरलोभनीयौ नातिप्रपञ्च धृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवान् ददर्श। दूरात्रथात् समवरुह्य नमन्तमेनम् उत्ताप्य भक्तकुलमौलिम् अतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी प्राणिं प्रगृह्य सबलोऽथ गृहं निनेथ। नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां विषमय्यवार्तां गोपेषु भूपतिनिदेश कथां निवेद्य नानाकथाभिरिहतेन निशामनैषी। चन्द्रागृहे किमुत चन्द्र भगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथ भाया। श्रीकृष्ण शरणं मम सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गो